ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ विवाहसूक्तम् सत्येनोत्तभिता भूमिस्सूर्येणोत्तभिता द्यौः ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अधिश्रितः सोमेनादित्या बलिनः सोमेन पृथिवीमही अथो नक्षत्राणामेषामुपस्थे सोम आहितः सोमं मन्यते पपिवान्यत्सं विंशन्त्यौषधिं सोमय्यं ब्रह्माणो विदर्णतस्याश्नातिकश्चन आच्छद्विधानैर्गुपितो बार्हतैः सोमरक्षितः ग्राम्णामिच्छृण्वन् तिष्ठसि न ते अश्नाति पार्थिवः यत्मा देव प्रपिबन्ति तत आप्यायसे पुनः वायुः सोमस्य रक्षिता समानां मास आकृतिः रैभ्या आसीदनुदेदी नाराशंसीन्योचनी सूर्याया भद्रमिद्वासो गाथयैति परिष्कृतम् चित्तिरा उपबर्हणं चक्षुरा अभ्यञ्जनम् द्यौर्भूमिः कोश आसीद्यतजात् सूर्यापतिम् स्तोमा आसन् प्रतिधयः कुरीरं छन्द ओपशः सूर्याया अश्विना वराग्निरासीत्पुरोगवः सोमो वधोजुरभवदश्विनास्तामुभावरा सूर्यायत्पत्येशं सन्तीं मनसा सविता ददात् मनो अस्या अन आसीद्यौरासीदुतच्छतिः शुक्रावनड्वाहावास्तायदजात् सूर्यागृहम् रुक्सामाभ्यामभिहितौ गावौ ते सामनावितः श्रोत्रन्ते चक्रे आस्तान् दिवि पन्थाश्चराचरः शुचीते चक्रे जात्या व्यानो अक्ष आहतः अनो मनस्मयं सूर्यारोहत्प्रजतिपतिम् सूर्याया वहतुः प्रागात्सवितायमवासृजत् अघासु हन्यन्ते गावोऽर्जुन्योः परिजुह्यते यदश्विना पृच्छमानावजातन्त्रिचक्रेण वहतुं सूर्यायाः विश्वे देवा अनुतद्वामजानन्पुत्रः पितरा ववृणीत पूषा यतयातं शुभस्पतिमरेजं सूर्यामुपा क्वैकञ्चक्रं वामासीत् क्व देष्ट्रायतस्थतुः द्वेते चक्रे सूर्ये ब्रह्माण ऋतुथा विदुः अथैकञ्चक्रं यद्गुहा तदद्धातज इद्विदुः सूर्यायै देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रचेतस इदन्तेभ्यो करन्नमः पूर्वा परञ्चरतो माजयैतौ शिशो क्रीळन्तौ परिजातो अध्वरम् विश्वान्यन्यो भुवनाभितष्ट ऋतुंरन्यो विदधज्जायते पुनः नवो नवो भवति जाजमानोऽह्नाङ्केतुरुषसामेत्यग्रम् भागं देवेभ्यो विदधात्याजन् प्रचन्द्रमा स्थिरते दीर्घमायुः
सुखिं शुकं शल्मलिं विश्वरूपं हिरण्यवर्णं सुवृतं सुचक्रम् आरोह सूर्ये अमृतस्य लोकं स्योनं पत्ये वहतं गृणश्वा उदीर्ष्वातः पतिपतिह्ये एषा विश्वा वसुन्नमसा गीर्भिरीळे अन्यामिच्छपितृशतं व्यक्तां सते भागो धनुषा तस्य विद्धि उदीर्ष्वातो विश्वावसो नमसेडामहे त्वा अन्यामिच्छप्रफर्व्या अंसञ्जायां पत्या स्रजा अनृक्षरा रुदवः सन्तु पन्था जेभिः सखा योजन्ति नो वरेजम् समर्णयमा सम्भगो नो निनीयात् सञ्जास्पत्यं सुजममस्तु देवाः प्रत्वा मुञ्चामि वरुणस्य पाशाद्येन त्वा बध्नात् सविता सुषेवाः ऋतस्य योनौ सुकृतस्य लोके रिष्टान् त्वा सहपत्या दधामि प्रेतो मुञ्चामि नामुतस्तु बद्धा ममुतस्करम् यथेदमिन्द्रमीड्वस्व पुत्रा सुभगा सती पूषा त्वेतो न यतो हस्तगृह्याश्विना त्वा प्रवहतां रथेन गृहान् गच्छ गृहपत्नी यथासो वशिनी त्वं विदथमावदासी इह प्रिजं प्रजजा ते समृद्ध्यतामस्मिन् गृहे गार्हपत्याय जागृहि येनापत्या तन्वा अंसं सृजस्वाधा जिव्री विदथमावदाथः नीललोहितं भवति कृत्या शक्तिर्व्यज्यते एधन्ते अस्याज्ञातयः पतिर्बन्धेषु बध्यते परादेहिषा मूल्यं ब्रह्मभ्यो विभजावसु कृत्यैषा पद्मती भूत्व्याजाजा विशते पतिम् अश्रीरा तनूर्भवति रुषति पापया भुजा पतिर्जद्वद्भो ओवाससा स्वमङ्गमभिधित्सते ये बध्वश्चन्द्रं वहति यक्ष्माजन्ति जनादनु पुनस्तान्यग्निजा देवा नजन्तु जत आगताः मा विदन् परिपन्थि नो ज आसीदन्ति दम्पती सुगेभिर्दुर्गमतीतामपत्रान् त्वरातजः सुमङ्गलीरिजं वधूरिमां समेत पश्यत सौभाग्यमस्यै दत्त्वा जाथास्तं विपरेतना तृष्टमेतत्कटुकमेतदपाष्ठवद्विषवन्नैतदत्तवे सूर्याय्यो ब्रह्मा विद्यात् स इद्वाधूजमर्हति आशसनं विशसनमथो अधिविकर्तनम् सूर्यायाः पश्य रूपाणि तानि ब्रह्मा तु शुन्धति गृह्णामि ते सौभगत्वा जहस्तं मजापत्या जददष्टिर्जथासाः भगो अर्जमा सविता पुरन्धर्मह्यन् त्वा दुर्गार्हपत्याय देवाः ताम्बूषं शिवतमा मे रजस्वजस्यां बीजं मनुष्या अवपन्ति यान ऊरु उशति विश्रजा तेजस्यामुषन्तः प्रहरामशेपम् तुभ्यमग्ने पर्यवहन् सूर्यां वहतु नासः पुनः पतिभ्यो जायान्दा अग्ने प्रजजासः पुनः पत्नीमग्निरदादायुषा सह वर्चसा
दीर्घायुरस्याजःपतिर्जीवाति शतदशतम् सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः तृतीयो अग्निस्ते पतिः तुरीयस्ते मनुष्यजाः सोमो ददद्गन्धर्वाय गन्धर्वो ददद्ग्नजे रजिञ्च पुत्रांश्चादादग्निर्मह्यमथो इमाम् इहैवस्तम् आवियौष्टम् विश्वमायुर्व्यश्नुतम् क्रीळन्तौ पुत्रैर्नप्तृभिर्मोदमानौ स्वे गृहे आनः प्रजाञ्जनयतु प्रजापतिराजरसाजसमनत्वर्यमा अदुर्मङ्गलेः पतिलोकमाविशशन्नो भवद्विपदे सञ्चतुष्पदे अघोरचक्षुरपजिघ्नेति शिवा पशुभ्यः सुमनाः सुवर्चाः वीरसूर्देवकामास्यो नाशन्नो भवद्विपदे सञ्चतुष्पदे इमां त्वमिन्द्रमीड्वस्तु पुत्रां सुभगां कृणु दशास्यां पुत्रानाधेहि पतिमेकादशं कृधि सम्राज्ञीश्वशुरे भव सम्राज्ञीश्वश्वरां भव ननान्दरि सम्राज्ञी भव सम्राज्ञी अधिदेवृषु समञ्जन्तु विश्वे देवाः समापो हृदजानिनौ सम्मातरिष्वा सन्धाता समुदेष्ट्री दधातु नौ अविधवा भव वर्षाणि शतं साग्रन्तु सुव्रता तेजस्वी च यशस्वी च धर्मपत्नी पतिव्रता जनयद्बहुपुत्राणि मा च दुःखल्लभेत् क्वचित् भर्ता ते सोमपा नित्यं भवेद्धर्मपरायणः अष्टपुत्र भवत्वं च सुभगा च पतिव्रता भर्तश्चैव पितर्भ्रातर्हृदयानन्दिनी सदा इन्द्रस्य तु यथेन्द्राणि श्रीधरस्य यथा श्रिया शङ्करस्य यथा गौरी तद्भर्तुरपि भर्तरी अत्रेर्यथानुसूजा स्याद्वसिष्ठस्याप्यरुन्धती कौशिकस्य यथा सती तथा त्वमपि भर्तरि ध्रुवैधिपो श्यामयि मह्यं त्वादाद्बृहस्पतिः मजापत्या प्रजापती सञ्जीव शरदशतम्